श्रीवामनस्तोत्रं लोमहर्ष उवाच देवदेवो जगद्यो नीरयो निजगदादिजा अनादिरादिर्विश्वस्या वरेण्यो वरदो हरिः परावराणां परमः परा परसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथः सोचिन्त्यो गर्भतां गतः प्रभुः प्रभूनां परमः पराणामनादिमद्यो भगवानन्तः त्रैलोक्यमंसेन सनाधमिकः कर्तुं महात्मादि तिजोऽवतीर्णः नयस्य रुद्रो न च पद्मयो निर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयस्वरूपं स वासुदेवाः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवम् भृतान्यशेषानि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यम् नयस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपिता सर्वपितामहत्यैस्तं वासुदेवं प्रणमामि देवम् रूपस्य चक्षुर्ग्रहणी त्वगेशा स्पर्शग्रहित्रीरसनारसस्या ग्राणं च गन्धग्रहणे नियुक्तं न ग्राणचेक्षुश्रवणादि तस्य स्वयं प्रकाशः परमार्दतो यः सर्वेश्वरो वेदितव्यसयुक्त्या सेक्यं तमीड्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीसितारम् येनैकदं स्ेन समुद्रुतेयं धराचलाधारयतीह सर्वम् सेते ग्रसित्वा सकलं जगद्यातिमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंसावतीर्णा न च यो न गर्भे हृतानि तेजांसि महासुराणाम् नमामि तं देवमनन्तमीशं अशेषसंसारतरोः कुटारम् देवो जगद्यो निरयं महात्मा सषोडसांसे नमः सुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो हृतानि वस्तेन बलं वपुंषि इति वामनपुराणान्तर्गत श्रीवामनस्तोत्रं सम्पूर्णम्